श्रीबटुकभैरवकवचं महादेव उवाच। ॐ अस्य श्रीबटुकभैरवकवचस्य आनन्दभैरवऋषिस्तिष्ठुप्छन्दः श्रीबटुकभैरवो देवता बं बीजं ह्रीं शक्तिः। ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। गोपनीयं प्रयत्नेन मातृकाजारजो यथा। ॐ सहस्रारे महाचक्री कर्पूरधवले गुरुः। पातु मां बटुको देवो भैरवः सर्वकर्मसु। पूर्वस्यामसिताङ्गो मां दिशु रक्षतु सर्वदा। आग्नेयां चारुरो पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे। वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः। भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा। संहार भैरवः पायात् ईशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः। वामदेवो वनान्ती च वने घोरस्तथा अवतु। जले तत्पुरुषः पातु स्थले शान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकनी पुत्रकः पातु दारांस्तु लाकिनीसुतः। पातु शाकिनी का पुत्रः सैन्यं वैकालभैरवः। मालिनी पुत्रकः पातु पशून् अश्वान् गजांस्तथा। महाकालो अवतु क्षेत्रं श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। एतत् कवचमीशान तौ स्नेहात् प्रकाशितं। नाख्येयं नरलोकेषु सारभूतं सुरप्रियं। यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं। न देयं परशिष्येभ्यो कृपणेभ्यश्च शङ्कर। यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल। अनेन कवचेनैव रक्षां कृत्वा विचक्षणः। विचरन्यत्र कुत्रापि न विघ्नैः परिभूयति। मन्त्रेण रक्षते योगी कवचं रक्षकं यतः। तस्मात् सर्वप्रयत्नेन सुदुर्लभं पापचेतसां। भूर्जेरम्भात्वचिवापि लिखित्वा विधिवत् प्रभो। कुङ्कुमेनाष्टगन्धेन गोरोचननैश्च केसरैः। धारयेत् पाठयित्वापि सम्पठेद्वापि नित्यशः। सम्प्राप्नोति फलं सर्वं नात्र कार्याविचारेण। सततं पठयति यत्र तत्र भैरवसंस्थितिः। न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं। नमो भैरवदेवाय सर्वभूताय वै नमः। नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। गोपनीयं प्रयत्नेन मातृकाजारजो यथा। ॐ सहस्रारे महाचक्री कर्पूरधवले गुरुः। पातु मां बटुको देवो भैरवः सर्वकर्मसु। पूर्वस्यामसिताङ्गो मां दिशु रक्षतु सर्वदा। आग्नेयां चारुरो पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे। वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः। भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा। संहार भैरवः पायात् ईशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः। वामदेवो वनान्ती च वने घोरस्तथा अवतु। जले तत्पुरुषः पातु स्थले शान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकनी पुत्रकः पातु दारांस्तु लाकिनीसुतः। पातु शाकिनी का पुत्रः सैन्यं वैकालभैरवः। मालिनी पुत्रकः पातु पशून् अश्वान् गजांस्तथा। महाकालो अवतु क्षेत्रं श्रियं मे सर्वतो गिरा।
वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तौ स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नैः परिभूयति मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन सुदुर्लभं पापचेतसां भूर्जेरम्भात्वचिवापि लिखित्वा विधिवत् प्रभो कुङ्कुमेनाष्टगन्धेन गोरोचननैश्च केसरैः धारेत् पाठयित्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्याविचारेण सततं पठयति यत्र तत्र भैरवसंस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः गोपनीयं प्रयत्नेन मातृका जारजो यथा ॐ सहस्रारे महाचक्री कर्पूरधवले गुरुः पातु मां वटुको देवो भैरवः सर्वकर्मसु पूर्वश्यामसिताङ्गो मां दिशु रक्षतु सर्वदा आग्नेयां चारुरूपातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवो वनान्ते च वने घोरस्तथा अवतु जले तत्पुरुषः पातु स्थले शान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकनी पुत्रकः पातु दारास्तु लाकिनी सुतः पातु शाकिनी का पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशून् अश्वान् गजांस्तथा महाकालो अवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तौ स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नैः परिभूयति मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन सुदुर्लभं पापचेतसां भूर्जेरम्भात्वचिवापि लिखित्वा विधिवत् प्रभो कुङ्कुमेनाष्टगन्धेन गोरोचननैश्च केसरैः धारेत् पाठयित्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्याविचारेण सततं पठयति यत्र तत्र भैरवसंस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः गोपनीयं प्रयत्नेन मातृका जारजो यथा ॐ सहस्रारे महाचक्री कर्पूरधवले गुरुः पातु मां वटुको देवो भैरवः सर्वकर्मसु पूर्वश्यामसिताङ्गो मां दिशु रक्षतु सर्वदा आग्नेयां चारुरूपातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे
वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः। भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा। संहार भैरवः पायात् ईशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः। वामदेवो वनान्ती च वने घोरस्तथा अवतु। जले तत्पुरुषः पातु स्थले शान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकनी पुत्रकः पातु दारास्तुलाकिनी सुतः। पातु शाकिनी का पुत्रः सैन्यं वै कालभैरवः। मालिनी पुत्रकः पातु पशून् अश्वान् गजांस्तथा। महाकालो अवतु क्षेत्रं श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। एतत् कवचमीशान तौ स्नेहात् प्रकाशितं। नाख्येयं नरलोकेषु सारभूतं सुरप्रियं। यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं। न देयं परशिष्येभ्यो कृपणेभ्यश्च शङ्कर। यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल। अनेन कवचेनैव रक्षां कृत्वा विचक्षणः। विचरन्यत्र कुत्रापि न विघ्नैः परिभूयति। मन्त्रेण रक्षते योगी कवचं रक्षकं यतः। तस्मात् सर्वप्रयत्नेन सुदुर्लभं पापचेतसां। भूर्जेरम्भात्वचिवापि लिखित्वा विधिवत् प्रभो। कुङ्कुमेनाष्टगन्धेन गोरोचननैश्च केसरैः। धारयेत् पाठयित्वापि सम्पठेद्वापि नित्यशः। सम्प्राप्नोति फलं सर्वं नात्र कार्याविचारेण। सततं पठयति यत्र तत्र भैरवसंस्थितिः। न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं। नमो भैरवदेवाय सर्वभूताय वै नमः। नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। गोपनीयं प्रयत्नेन मातृका जारजो यथा। ॐ सहस्रारे महाचक्री कर्पूरधवले गुरुः। पातु मां वटुको देवो भैरवः सर्वकर्मसु। पूर्वस्यामसिताङ्गो मां दिशु रक्षतु सर्वदा। आग्नेयां चारुरो पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे। वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः। भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा। संहार भैरवः पायात् ईशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः। वामदेवो वनान्ती च वने घोरस्तथा अवतु। जले तत्पुरुषः पातु स्थले शान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकनी पुत्रकः पातु दारास्तुलाकिनी सुतः। पातु शाकिनी का पुत्रः सैन्यं वै कालभैरवः। मालिनी पुत्रकः पातु पशून् अश्वान् गजांस्तथा। महाकालो अवतु क्षेत्रं श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। एतत् कवचमीशान तौ स्नेहात् प्रकाशितं। नाख्येयं नरलोकेषु सारभूतं सुरप्रियं। यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं। न देयं परशिष्येभ्यो कृपणेभ्यश्च शङ्कर। यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल। अनेन कवचेनैव रक्षां कृत्वा विचक्षणः। विचरन्यत्र कुत्रापि न विघ्नैः परिभूयति। मन्त्रेण रक्षते योगी कवचं रक्षकं यतः। तस्मात् सर्वप्रयत्नेन सुदुर्लभं पापचेतसां। भूर्जेरम्भात्वचिवापि लिखित्वा विधिवत् प्रभो। कुङ्कुमेनाष्टगन्धेन
गोरोचननैश्च केसरैः धारयेत् पाठयिद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्याविचारेण सततं पठयति यत्र तत्र भैरवसंस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। गोपनीयं प्रयत्नेन मातृका जारजो यथा ॐ सहस्रारे महाचक्री कर्पूरधवले गुरुः पातु मां वटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशु रक्षतु सर्वदा आग्नेयां चारुरूपातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवो वनान्ती च वने घोरस्तथा अवतु जले तत्पुरुषः पातु स्थले शान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकनी पुत्रकः पातु दारांस्तु लाकिनी सुतः पातु शाकिनी का पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशून् अश्वान् गजांस्तथा महाकालो अवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तौ स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नैः परिभूयति मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन सुदुर्लभं पापचेतसां भूर्जेरम्भात्वचिवापि लिखित्वा विधिवत् प्रभो कुङ्कुमेनाष्टगन्धेन गोरोचननैश्च केसरैः धारयेत् पाठयिद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्याविचारेण सततं पठयति यत्र तत्र भैरवसंस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। गोपनीयं प्रयत्नेन मातृका जारजो यथा ॐ सहस्रारे महाचक्री कर्पूरधवले गुरुः पातु मां वटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशु रक्षतु सर्वदा आग्नेयां चारुरूपातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवो वनान्ती च वने घोरस्तथा अवतु जले तत्पुरुषः पातु स्थले शान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकनी पुत्रकः पातु दारांस्तु लाकिनी सुतः पातु शाकिनी का पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु
पशून् अश्वान् गजांस्तथा महाकालो अवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तौ स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नैः परिभूयति मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन सुदुर्लभं पापचेतसां भूर्जेरम्भात्वचिवापि लिखित्वा विधिवत् प्रभो कुङ्कुमेनाष्टगन्धेन गोरोचननैश्च केसरैः धारयेत् पाठयित्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्याविचारेण सततं पठयति यत्र तत्र भैरवसंस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः गोपनीयं प्रयत्नेन मातृकाजारजो यथा ॐ सहस्रारे महाचक्री कर्पूरधवले गुरुः पातु मां वटुको देवो भैरवः सर्वकर्मसु पूर्वश्यामसिताङ्गो मां दिशु रक्षतु सर्वदा आग्नेयां चारुरूपातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवो वनान्ते च वने घोरस्तथा अवतु जले तत्पुरुषः पातु स्थले शान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकनी पुत्रकः पातु दारास्तु लाकिनीसुतः पातु शाकिनी का पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशून् अश्वान् गजांस्तथा महाकालो अवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तौ स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नैः परिभूयति मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन सुदुर्लभं पापचेतसां भूर्जेरम्भात्वचिवापि लिखित्वा विधिवत् प्रभो कुङ्कुमेनाष्टगन्धेन गोरोचननैश्च केसरैः धारयेत् पाठयित्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्याविचारेण सततं पठयति यत्र तत्र भैरवसंस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः गोपनीयं प्रयत्नेन मातृकाजारजो यथा ॐ सहस्रारे महाचक्री कर्पूरधवले गुरुः पातु मां वटुको देवो भैरवः सर्वकर्मसु पूर्वश्यामसिताङ्गो मां दिशु रक्षतु सर्वदा आग्नेयां चारुरूपातु
दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवो वनान्ती च वने घोरस्तथा अवतु जले तत्पुरुषः पातु स्थले शान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकनी पुत्रकः पातु दारास्तुलाकिनी सुतः पातु शाकिनी का पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु पशून् अश्वान् गजांस्तथा महाकालो अवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तौ स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नैः परिभूयति मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन सुदुर्लभं पापचेतसां भूर्जेरम्भात्वचिवापि लिखित्वा विधिवत् प्रभो कुङ्कुमेनाष्टगन्धेन गोरोचननैश्च केसरैः धारयेत् पाठयित्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्याविचारेण सततं पठयति यत्र तत्र भैरवसंस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः गोपनीयं प्रयत्नेन मातृका जारजो यथा ॐ सहस्रारे महाचक्री कर्पूरधवले गुरुः पातु मां वटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशु रक्षतु सर्वदा आग्नेयां चारुरो पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवो वनान्ती च वने घोरस्तथा अवतु जले तत्पुरुषः पातु स्थले शान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकनी पुत्रकः पातु दारास्तुलाकिनी सुतः पातु शाकिनी का पुत्रः सैन्यं वैकालभैरवः मालिनी पुत्रकः पातु पशून् अश्वान् गजांस्तथा महाकालो अवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तौ स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नैः परिभूयति मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन सुदुर्लभं पापचेतसां
भूर्जेरम्भात्वचिवापि लिखित्वा विधिवत् प्रभो कुङ्कुमेनाष्टगन्धेन गोरोचननैश्च केसरैः धारयेत् पाठयित्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्याविचारेण सततं पठयति यत्र तत्र भैरवसंस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। गोपनीयं प्रयत्नेन मातृका जारजो यथा ॐ सहस्रारे महाचक्री कर्पूरधवले गुरुः पातु मां वटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशु रक्षतु सर्वदा आग्नेयां चारुरूपातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा संहार भैरवः पायात् ईशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवो वनान्ते च वने घोरस्तथा अवतु जले तत्पुरुषः पातु स्थले शान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः हाकनी पुत्रकः पातु दारास्तु लाकिनीसुतः पातु शाकिनी का पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशून् अश्वान् गजांस्तथा महाकालो अवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा एतत् कवचमीशान तौ स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सुरप्रियं यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभं न देयं परशिष्येभ्यो कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल अनेन कवचेनैव रक्षां कृत्वा विचक्षणः विचरन्यत्र कुत्रापि न विघ्नैः परिभूयति मन्त्रेण रक्षते योगी कवचं रक्षकं यतः तस्मात् सर्वप्रयत्नेन सुदुर्लभं पापचेतसां भूर्जेरम्भात्वचिवापि लिखित्वा विधिवत् प्रभो कुङ्कुमेनाष्टगन्धेन गोरोचननैश्च केसरैः धारयेत् पाठयित्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति फलं सर्वं नात्र कार्याविचारेण सततं पठयति यत्र तत्र भैरवसंस्थितिः न शक्नोमि प्रभावं वै कवचस्यास्य वर्णितुं नमो भैरवदेवाय सर्वभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। इति श्री बटुक भैरव कवचम संपूर्ण।